नमस्ते। सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। केरळराज्ये तृतीय वन्दे भारत रेल्यानस्य आगमनं सत्वरं भविष्यतीति जानाति। केरळीयानाम् इष्ट उद्याननगरं बेङ्गळूर् देशं प्रति एर्णाकुलं रेल् निस्थानात् एव रेल्यानस्य प्रस्थानं भविष्यति इति ज्ञायते। भाजपा केरळ राज्य अध्यक्षः राजीव चन्द्रशेखर महोदयः स्वस्य फेस्बुक द्वारा एतद् वृत्तान्तं न्यवेदयत्। बेङ्गळूरुदेशात् कैरल्यां वन्दे भारत रेल्यानस्य आवश्यकता बहुवर्षात् पूर्वं रेल्यात्रिकाः अभ्यर्थयन्ति स्म। उत्सववेलायां वर्धितशुल्कानि बस् प्रभृति वाहनेभ्यः दत्त्वा एव केरळीयाः स्वेषु गृहेषु आगच्छन्ति प्रत्यागच्छन्ति च। अधिक रेल्यानानां सान्निध्ये बस् वाहनेभ्यः वर्धितरूप्यकाणि न दातव्यानि इति समाश्वासः यात्रिकानां कृते सन्ति। कार्षिक मृगसंरक्षण भक्ष्य संस्करण मत्स्यबन्धन मेखलायां 240,000 कोटि रूप्यकाणां 100 पद्धतीनां प्रारम्भं प्रधानमन्त्री श्री नरेन्द्र मोदी महोदयः निरवहत्। भारतराष्ट्रस्य 100 कार्षिक पश्चात्तरमण्डलानि निर्णीय तेषु मण्डलेषु कार्षिकाभिवृद्धेः संवर्धनार्थं धनधान्यकृषियोजना पद्धतिः, धान्यानाम् उत्पादने स्वयं पर्याप्तार्थं पल्स् आत्मनिर्भरता मिशन पद्धतिश्च येषाम् अन्तर्भवन्ति। विविधराज्येभ्यः चिदेभ्यः 18 कर्षकेभ्यः सह श्री नरेन्द्र मोदीजी भाषणं कृतवान् अस्ति। केरलेषु कासर्गोड, कण्णूर, कोळिकोड मण्डलानि चिदानि सन्ति। धन्यवादः।